श्री गणेशाय नमः। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः। जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः। वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः। पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः। विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं। य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत्
पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि।
उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षो वालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेबरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकार्णवतारणाय
कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत कवच। अस्य श्री हनुमत कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरूपात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः
कंठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय
भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकीशोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेबरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्रम्।
मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवचम्।
अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकीशोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेबरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः अथ श्री ऋणमोचक मंगल स्तोत्र मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभागो
भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्रम्। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि।
उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षो वालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकीशोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेबरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकार्णवतारणाय
कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो
मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामह्निपातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय
भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु। अथ श्री हनुमत् कवच। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान् देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुनी मारुतिः पातु ऊरू पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमाश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेबरं मामह्नि पातु सर्वज्ञः पातु रात्रौ महायशाः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीव महामनुप्रभावः। अथ श्री ऋणमोचक मंगल स्तोत्र।
मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वशत्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री दारिद्र्यदहन शिव स्तोत्र। विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठेन्नित्यं स हि स्वर्गमवाप्नुयात्। श्री हनुमत् मंगलदेव शाम्ब सदा शिवार्पणमस्तु।